श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। आहृत्य चाबला सुप्ता निद्रा बलपराजिताः आहृत्य चाबला सुप्ता निद्रा बलपराजिताः तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजम् तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजम् आहृत्य चाबला सुप्ता निद्रा बलपराजिताः तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजम्। नात्यर्थं स्पन्दते चित्रम् प्राप्य मन्दमिवानिलम् नात्यर्थं स्पन्दते चित्रम् प्राप्य मन्दमिवानिलम् चन्दनस्य च शीतस्य शीधोर्मधुरसस्य च चन्दनस्य च शीतस्य शीधोर्मधुरसस्य च नात्यर्थं स्पन्दते चित्रं प्राप्य मन्दमिवानिलम् चन्दनस्य च शीतस्य शीतोर्मधुरसस्य च विविधस्य च माल्यस्य धूपस्य विविधस्य च विविधस्य च माल्यस्य धूपस्य विविधस्य च बहुधा मारुतस्तत्र गन्धं विविधमुद्वहन् बहुधा मारुतस्तत्र गन्धं विविधमुद्वहन् विविधस्य च माल्यस्य धूपस्य विविधस्य च बहुधा मारुतस्तत्र गन्धं विविधमुद्वहन् रसानां चन्दनानां च धूपानां चैव मूर्छितः रसानां चन्दनानां च धूपानां चैव मूर्छितः प्रवमौ सुरभिर्गन्धो विमाने पुष्पके तदा प्रवमौ सुरभिर्गन्धो विमाने पुष्पके तदा रसानां चन्दनानां च धूपानां चैव मूर्छितः प्रवमौ सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गनाः श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गनाः काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गनाः काश्चित् काञ्चनवर्णाङ्ग्यः
प्रमदा राक्षसालये तासां निद्रावशत्वाच तासां निद्रावशत्वाच मदनेन च मूर्छितम् मदनेन च मूर्छितम् तासां निद्रावशत्वाच तासां निद्रावशत्वाच मदनेन च मूर्छितम् मदनेन च मूर्छितम् पद्मिनीनां प्रसुप्तानां पद्मिनीनां प्रसुप्तानां रूपमासीद्यथैव हि रूपमासीद्यथैव हि पद्मिनीनां प्रसुप्तानां पद्मिनीनां प्रसुप्तानां रूपमासीद्यथैव हि रूपमासीद्यथैव हि तासां निद्रावशत्वाच मदनेन च मूर्छितम् पद्मिनीनां प्रसुप्तानां रूपमासीद्यथैव हि एवं सर्वम् अशेषेण एवं सर्वम् अशेषेण रावणान्तः पुरं कपिः रावणान्तः पुरं कपिः एवं सर्वम् अशेषेण एवं सर्वम् अशेषेण रावणान्तः पुरं कपिः रावणान्तः पुरं कपिः ददर्श सुमहातेज ददर्श सुमहातेज न ददर्श च जानकी न ददर्श च जानकी ददर्श सुमहातेज ददर्श सुमहातेज न ददर्श च जानकी न ददर्श च जानकी एवं सर्वम् अशेषेण रावणान्तः पुरं कपिः ददर्श सुमहातेज न ददर्श च जानकी निरीक्षमाणश्च तदा निरीक्षमाणश्च तदा तास्त्रियः स महाकपिः तास्त्रियः स महाकपिः निरीक्षमाणश्च तदा निरीक्षमाणश्च तदा तास्त्रियः स महाकपिः तास्त्रियः स महाकपिः जगाम महतीं चिन्तां जगाम महतीं चिन्तां धर्मसाध्वसशङ्कितः धर्मसाध्वसशङ्कितः जगाम महतीं चिन्तां जगाम महतीं चिन्तां धर्मसाध्वसशङ्कितः धर्मसाध्वसशङ्कितः निरीक्षमाणश्च तदा तास्त्रियः स महाकपिः जगाम महतीं चिन्तां धर्मसाध्वसशङ्कितः परदारावरोधस्य परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् प्रसुप्तस्य निरीक्षणम् परदारावरोधस्य परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थम् इदं खलु ममात्यर्थम् धर्मलोपं करिष्यति धर्मलोपं करिष्यति इदं खलु ममात्यर्थम् इदं खलु ममात्यर्थम् धर्मलोपं करिष्यति धर्मलोपं करिष्यति परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थम् धर्मलोपं करिष्यति न हि मे परदाराणां न हि मे परदाराणां दृष्टिर्विषयवर्तिनी दृष्टिर्विषयवर्तिनी न हि मे परदाराणां न हि मे परदाराणां दृष्टिर्विषयवर्तिनी दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः अयं चात्र मया दृष्टः परदारपरिग्रहः परदारपरिग्रहः अयं चात्र मया दृष्टः अयं चात्र मया दृष्टः परदारपरिग्रहः परदारपरिग्रहः न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः परदारपरिग्रहः तस्य प्रादुरभूचिन्ता तस्य प्रादुरभूचिन्ता पुनरन्या मनस्विनः पुनरन्या मनस्विनः तस्य प्रादुरभूचिन्ता तस्य प्रादुरभूचिन्ता पुनरन्या मनस्विनः पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कार्यनिश्चयदर्शिनी निश्चितैकान्तचित्तस्य निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कार्यनिश्चयदर्शिनी तस्य प्रादुरभूचिन्ता
पुनरन्यामनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्टा मया सर्वा कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः विश्वस्ता रावणस्त्रियः कामं दृष्टा मया सर्वा कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः विश्वस्ता रावणस्त्रियः न हि मे मनसः किञ्चिद् न हि मे मनसः किञ्चित् वैकृत्यमुपपद्यते वैकृत्यमुपपद्यते न हि मे मनसः किञ्चिद् न हि मे मनसः किञ्चित् वैकृत्यमुपपद्यते वैकृत्यमुपपद्यते कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः न हि मे मनसः किञ्चित् वैकृत्यमुपपद्यते मनो हि हेतु सर्वेषां मनो हि हेतु सर्वेषाम् इन्द्रियाणां प्रवर्तने इन्द्रियाणां प्रवर्तने मनो हि हेतु सर्वेषां मनो हि हेतु सर्वेषाम् इन्द्रियाणां प्रवर्तने इन्द्रियाणां प्रवर्तने शुभाशुभास्वस्थासु शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितम् तच्च मे सुव्यवस्थितम् शुभाशुभास्वस्थासु शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितम् तच्च मे सुव्यवस्थितम् मनो हि हेतु सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितम् नान्यत्र च मया शक्य नान्यत्र च मया शक्य वैदेही परिमार्गितुम् वैदेही परिमार्गितुम् नान्यत्र च मया शक्य नान्यत्र च मया शक्य वैदेही परिमार्गितुम् वैदेही परिमार्गितुम् स्त्रियो हि स्त्रीषु दृश्यन्ते स्त्रियो हि स्त्रीषु दृश्यन्ते सर्वथा परिमार्गणे सर्वदा परिमार्गणे स्त्रियो हि स्त्रीषु दृश्यन्ते स्त्रियो हि स्त्रीषु दृश्यन्ते सर्वथा परिमार्गणे सर्वदा परिमार्गणे नान्यत्र च मया शक्य वैदेही परिमार्गितुम् स्त्रियो हि स्त्रीषु दृश्यन्ते सर्वदा परिमार्गणे यस्य सत्त्वस्य या योनिः यस्य सत्त्वस्य या योनिः तस्यां तत्परिमृग्यते तस्यां तत्परिमृग्यते यस्य सत्त्वस्य या योनिः यस्य सत्त्वस्य या योनिः तस्यां तत्परिमृग्यते तस्यां तत्परिमृग्यते न शक्या प्रमदा नष्टा न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुम् मृगीषु परिमार्गितुम् न शक्या प्रमदा नष्टा न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुम् मृगीषु परिमार्गितुम् यस्य सत्त्वस्य या योनिः तस्यां तत्परिमृग्यते न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुम् तदिदं मार्गितं तावत् तदिदं मार्गितं तावत् शुद्धेन मनसा मया शुद्धेन मनसा मया तदिदं मार्गितं तावत् तदिदं मार्गितं तावत् शुद्धेन मनसा मया शुद्धेन मनसा मया रावणान्तः पुरं सर्वं रावणान्तः पुरं सर्वं दृश्यते न च जानकी दृश्यते न च जानकी रावणान्तः पुरं सर्वं रावणान्तः पुरं सर्वं दृश्यते न च जानकी दृश्यते न च जानकी तदिदं मार्गितं तावत् शुद्धेन मनसा मया रावणान्तः पुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् नागकन्याश्च वीर्यवान् देवगन्धर्वकन्याश्च देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् अवेक्षमाणो हनुमान् नैवा पश्यति
पश्यत जानकीं नैवापश्यत जानकीम् अवेक्षमाणो हनुमान् अवेक्षमाणो हनुमान् नैव पश्यत जानकीं नैवापश्यत जानकीम् देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीम् तामपश्यन् कपिस्तत्र तामपश्यन् कपिस्तत्र पश्यंश्चान्या वरस्त्रियः पश्यंशान्या वरस्त्रियः तामपश्यन् कपिस्तत्र तामपश्यन् कपिस्तत्र पश्यंश्चान्या वरस्त्रियः पश्यंशान्या वरस्त्रियः अपक्रम्य तदा वीरः अपक्रम्य तदा वीरः प्रध्यातुम् उपचक्रमे प्रध्यातुम् उपचक्रमे अपक्रम्य तदा वीरः अपक्रम्य तदा वीरः प्रध्यातुम् उपचक्रमे प्रध्यातुम् उपचक्रमे तामपश्यन् कपिस्तत्र पश्यंशान्या वरस्त्रियः अपक्रम्य तदा वीरः प्रध्यातुम् उपचक्रमे स भूयस्तु परं श्रीमान् स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः मारुतिर्यत्नमासितः स भूयस्तु परं श्रीमान् स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः मारुतिर्यत्नमासितः आपानभूमिमुत्सृज्य आपानभूमिमुत्सृज्य तां विचेतुं प्रचक्रमे तां विचेतुम् प्रचक्रमे आपानभूमिमुत्सृज्य आपानभूमिमुत्सृज्य तां विचेतुं प्रचक्रमे तां विचेतुम् प्रचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमासितः आपानभूमिमुत्सृज्य तां विचेतुम् प्रचक्रमे इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये वाल्मीकीये आदिकाव्ये आदिकाव्ये चतुर्विंशतिसहस्रिकायां चतुर्विंशतिसहस्रिकायां संहितायां संहितायां सुन्दरकाण्डे सुन्दरकाण्डे पानभूमिविजयो नाम पानभूमिविजयो नाम एकादशः सर्गः एकादशः सर्गः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जानकीकान्तस्मरणं जय जय राम राम